हरिः ओम् सहस्रशीलिका पुरुषः सहस्राक्षः सहस्रपाद सभूमितुं सर्वत्र त्वजितदशाङ्गुलम् वेदकं सर्वं जद्भूतं यच्च भाव्यं मृतामृतशेषानो जगन्नेनातिरोहति एतावानस्य महिमानो जायाश्च भूता आदोष विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध उदयपुरुषः आदोषे भवतु नः ततो विद्वन्द्रामशासनानसने अपि ततो विराड जायते विराजो अधिपूरुकः स जातो अत्यरिच्यत भूमिमतो पुरः तस्मादद्या सर्वभूतः सम्भ्रतं प्रकृताच्च पशुताश्चक्रे वायव्यानारण्य ब्राह्म्याश्च जे तस्मादद्या सर्वभूतरिचः सामानि जगिरे छन्दांसि जगिरे तस्मादजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावो जगिरे तस्मात् जाता अजावय तं जगं रयिषिपोक्षन् पुरुषं जातमृतः तेन देवा अयजन्त साध्यारिभयश्च जे यत्पुरुषं जदरूपतिदा व्यतप्रयन्न रूपं किमस्यासि किं बाहुरुपादापुचेते ब्राह्मणो च मुखमासीत् बाहुराजन्यः कृतः उरूकस्य जगर्षः प्रज्ञागुं शूद्रो अजायत चन्द्रमा मनसो जातचक्षुषो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्ष्णोद्यो समव्रतः प्रज्ञां भूमिदेशः श्रोत्रा तथा लोकान् अकल्पयन् तत्पुरुषेणाभिता देवा जगन्मनुतन्वतः वसन्तो शासीताजं विद्मः शरदविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिदः स्मिताः देवा जगन्तन्वाना अवदन् पुरुषं पुरुषम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमा न्यासन्नः तेहनाकं महिमानः सचन्द्रजगद्रूपे साध्या सन्निदेवा हरिः ओम्।